अथ तृतीय अध्याय कर्मयोग। अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धि जनार्दनो तत्किं कर्मणि घोरे मां नियोजयसि केशवो। व्यामिश्रणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयःमाप्नुयाम्। श्री भगवान उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्त मया नघो ज्ञानयोगेन साङ्ख्यं कर्मयोगेन योगिनाम्। न कर्मणमनारम्भः नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यस्यनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि यातु तिष्ठत् कर्मकृत् कार्यते ह्यवशो कर्म सर्वप्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य यः आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते। यस्त्रिन्द्रियाणि मनसा नियम्यारभतेऽर्जुनो कर्मेन्द्रियैः कर्मयोगमशक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मोज्यायो ह्यकर्मणः शरीरो यात्रापि च ते न प्रसिद्ध्येद कर्मणो। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचरो। सह यज्ञा प्रजा सृष्ट्वा पुरवाच प्रजापति अनेन प्रशविश्वद्धो मेषवोष्टिस्तकामधु देवान् भावयतानेन ते देवा भावयन्तु वा परस्परं भावयन्तः श्रेयः परमवाप्स्यतो। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविता त्वयि दत्तान् प्रदावैभ्यो जो भुङ्क्ते तेन एव शम्। यज्ञशिष्टाशिनो सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते त्वेतघं पापा ये पचन्त्यात्मकारणात्। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवो यज्ञाद् भवति पर्जन्यो यज्ञो कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हजा अघायुरिन्द्रिया राम मोघं पार्थ स जीवति। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवो आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैवो तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयो। तस्मादशक्त सततं कार्यं कर्म समाचरो अशक्तो ह्यचरं कर्म परमाप्नोति पुरुषो। कर्मण्यैव हि संसिद्धि मा स्थिता जनकादयो। लोको संग्रहमेवापि संपश्यन् कर्तुमर्हसि यद् यदा चरति श्रेष्ठो तत्तदेवतरो जनः
स प्रमाणं कुरुते लोकोस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं स्त्रीषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदिज्झोऽयं न वर्तेयं जातु कर्मण्यतन्द्रितो मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशो उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तस्यामुपोहन्यामि मा प्रजः शक्तकर्मण्य विद्वांसा यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा शक्तो चिकीर्षुर्लोकसंग्रहम् न बुद्धिवेदं जनयेत् ज्ञानं कर्म संगिनं यो स सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशो अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्यविद्यो महाबाहो गुणकर्मो विभागयो गुणागुणेश वर्तन्तो इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नविदमन्दान् कृत्स्नभिन्न विचालयेत् मोहि शर्माणि कर्माणि संन्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्य विगतो जरः जे मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तः न श्रूयन्ते मुच्यन्ते तेऽपि कर्मभिः जे तेत्यदभ्यसूयन्ते नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसो सदृशं चेष्टशेषस्य प्रकृतिर्ज्ञानवानपि प्रकृतिं जानति भूतानि निग्रहो किं करिष्यति इन्द्रियोषेन्द्रियोरषार्थे रागद्वेषो व्यवस्थितौ त्वयर्णो वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मविगुण परधर्मात् सनुष्ठितात् स्वधर्मे निधनं श्रेयो परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषो अनिच्छान्यपि वार्ष्णेयो बलादेव नियोजितः। श्री भगवान उवाच काम एष क्रोध एष रजगुण समुद्भवः महाशन महापाप्ना विद्येनमिह वैरणम् धूमेनाव्रियते बह्निर्यथा दशो मलेन च जथोल्बेनावृतो गर्भो तथा तेनेदमावृतम् आवृतं ज्ञानमेतेनो ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषो ज्ञानमावृत्य देहिनम् तस्मात्त्वमिन्द्रियाणाद्यौ नियम्य भरतर्षभो पाप्मानं प्रजह्येनं
ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यो परं मनः मनसस्तु परा बुद्धिर्जो बुद्धे परतस्तु सा एवं बुद्धि परं बुद्धा संस्तुभ्यत्मानमात्मना जाहि शक्रं महाबाहो कामरूपं दुरासदम्। इति कर्मयोग नाम तृतीय अध्याय संपूर्ण।